अथ चतुश्लोकी भागवत प्रारंभ। ज्ञानं परं गुह्यं मे यद्विज्ञानसमन्वितं सरहस्यं तदङ्गञ्च गृहाण गदितं मया। यावानहं यथा भावो यद्रूपगुणकर्मकः तथैव तत्त्वविज्ञा नमोऽस्तु ते मदनुग्रहात्। अहमेवासमेवाग्रे नान्यद्यत् सदसत्परं पश्चादहं यदेतच्च यो वशिष्येत् सोऽस्म्यहं। ऋतेऽर्थं यत् प्रतीयेत् न प्रतीयेत् चात्मनि तद्विद्यादात्मनो माया यथा भासो यथा तमः। यथा महान्ति भूतानि भूतेषु चावचेष्वनु प्रविष्टान्यप्रविष्टानि तथा तेषु न तेष्वहम्। एतावदेव जिज्ञासं तत्त्वजिज्ञासुनात्मनः अन्वयव्यतिरेकाभ्यां यत्स्यात् सर्वत्र सर्वदा। एतन्मतसमातिष्ठ परमेन समाधिना भवाङ्कल्पविकल्पेषु न विमुह्यति कर्हिचित्।